सवितुर्वरेण्यं वरेण्यं सवितुस्तत्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यं सवितुर्वरेण्यं भर्गो भर्गो वरेण्यं सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि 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 धियो यो यो धियो धियो यो नो नो यो धियो धियो यो नः यो नो नो यो यो न प्रचोदयात् प्रचोदयात् नो यो यो न प्रचोदयात् न प्रचोदयात् प्रचोदयात् नो न प्रचोदयात् प्रचोदयादिति प्रचोदयात् ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपो ज्योतिरसो मृतं ब्रह्म भूर्भुवः सुवरो